मयि देवाद्रविणमायजन्ताम् मय्याधीरस्तु मयि देवहूतिः दैव्या होतारामणिजन्तपूर्वेरिष्टास्याम तनुवा सुवीराः दैवेशनर्वीरणकृणाद विश्वे देवादरिह वीरयध्वम् माहास्महि प्रदजामातनो भर्मारधामद्विगते सोमराजन् अग्निर्मन्यम् प्रतिनुदन् पुरस्ताददब्धो गोपाः परिपाहिनस्व येन सपत्ना अपदे भवन्तीन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरि स्पृशम् मोग्रम् चेत्तारमधिराजवक्रेण इमन्नो यज्ञम् विहवेतुषस्वास्य कुर्मो हरिवो मेधिनन्वा मयि देवाद्रविणमायजन्ताम् मय्याधीरस्तु मयि देवहूतिः दैव्या होतारामणिजन्तपूर्वेरिष्टास्याम तनुवा सुवीराः दैवेशनर्वीरणकृणाद विश्वे देवादरिह वीरयध्वम् माहास्महि प्रदजामातनो भर्मारधामद्विगते सोमराजन् अग्निर्मन्यम् प्रतिनुदन् पुरस्ताददब्धो गोपाः परिपाहिनस्व येन सपत्ना अपदे भवन्तीन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरि स्पृशम् मोग्रम् चेत्तारमधिराजवक्रेण इमन्नो यज्ञम् विहवेतुषस्वास्य कुर्मो हरिवो मे